श्रीपादुकासहस्रम् श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि प्रस्तावपद्धतिः प्रथमा सन्तः श्रीरङ्गपृत्वीषश्चरणत्राणशेखराः जयन्तीभुवनत्राणपदपङ्कजरेणवः सन्तः श्रीरङ्गपृत्वीषच्चरणत्राणशेखराः भुवनत्रा पदपङ्कजरेणवः भरताय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजां यदुपग्नमशेषतः पृथिव्यां प्रतितो राघवपादुक प्रभावः भरताय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजां यदुपग्नमशेषतः पृथिव्यां प्रतितो राघवपादुकप्रभावः वरणस्थोमैर्वकुलसमुनो वा सनामुद्वहन्ती आम्नायानां प्रकृतिमपरां संहितां दृष्टवन्तं पादे नित्यप्रणिहिति पादुके रङ्गभर्तुः त्वन्नामानां मुनिमिह भजे त्वामहं

भृतिभिः प्रथमोपगीतं स्तोस्यामि रङ्गपतिपादुकयोर्युगं तत् धत्ते मुकुन्दमणिपादुकयोर्निवेशात् मणिपादुकयोर्निवेशात् समतां मोक्तिः गङ्गाप्रवाहपतितस्य किया निवस्यात् रत्योदकस्य यमुना सलिलाद्विशेषः विज्ञापयामि किमपि प्रतिपन्नभीतिः प्रागेव रङ्गपतिविभ्रमपा पादुके त्वां व्यङ्क्तुं क्षमा सदसती विगताभ्यसूयाः सन्तःस्पृशन्तु सदये हृदयै स्तुतिं ते आश्रद्धधानमपि नन्वधुना स्वकीये स्तोत्रे नियोजयसि मां मणिपादुके त्वं देवः रङ्गपतिस्ततात्वे तस्यैव देवी देवि पङ्कजयोर्यथात्वं यदाधारं विश्वं गतिरपि च यस्तस्य परमा तमप्येकादत्से दिशसि जगतिं तस्य रुचिरां कथं साकंसारेर्द्रुहिणहर दुर्बोधमहिमा कवीनां क्षुद्राणां त्वमसि मणिपादुस्तुतिपदं श्रुता प्रज्ञा सम्पन्महितमहिमानः कतिकति स्तुवन्ति त्वां सन्तश्रुतिकुहरकण ण्डूहरगिरः अहं त्वल्पस्त्वद्वद्यदिध बहु जल्पामि तदपि त्वदायत्तं रङ्गशितिरमणपादावनिविदुः गदेशस्तौमित्वां त्रियुगचरणत्रायिणि ततो महिं नः का मम तु सम्पन्निरवधिः सुनालीढक्कामां भवतु सुरसिंदूर भगवती किम्भूता स तु सपदि सन्तापरहितः मितप्रेक्षालाभक्षणपरिणाम पञ्चशपदा मधुक्तिस्तव्येषामहितकविसम्भ्रम्भविषये न कश्येयं हरिचरणधात्री क्षितितले मुहुर्व्यात्याधूते मुखपवनविष्पूरजितमिव निःसन्देह निजापकर्षविषयोत्कर्षोऽपि हर्षोदया प्रत्यूडक्रमभक्तिवैभवभवद्वैयात्यवाचालितः रङ्गाधीशपदत्र वर्णनकृता रम्भेर्निगुम्बेर्गिरां नर्मस्वादिषु तुष्टुशतो मेजवा जृम्बन्ताम् भवदीयसिञ्जितसुधासन्दोहसन्देहदाः श्लाघागुर्णितचन्द्रशेखरजठा जङ्गाळगङ्गापयः त्रासादेशविशृङ्कलप् प्रसरणोत्सिक्ताः स्वयं सूक्तयः हिमवन्नळसेतुमध्यभाजाम् भरताभ्यार्चित पादु कवीनाम् अखिलेष्वस्मि निदम् प्रथमस्य शब्दराशेः अपदं रङ्गधुरीन पादुके त्वां गतभीतिरभिष्टुवन् विमोहात् परिहासेन विनोदयामि नातं वृत्तिभिर्बहुविधाभिराश्रिता वेङ्कटेश्वर कवेः सरस्वती अद्य रङ्गपतिरत्नपादुके नर्तकीव भवतीं निषेवताम् अपार खलु प्रसार

स्तुतिः अनुकृतनि जनादां सूक्त्या आपादयन्ति मनसि वचसि चत्वां सावधाना ममस्याः निशमयति यतासौ निद्रया दूरमुक्तः परिषदि सः लक्ष्म्या पादुके रङ्गनाथः इविहितस्तुतिरेष पदरक्षिणि भवति रङ्गनाथपदे तदुपरि कृतसपर्या नमतामिवनाकिनां शिरसि इति श्रीरङ्गनाथपादुकासहस्रे प्रस्तावपद्धतिः प्रथमा